ओङ्कारपञ्जरसुखीमुपनिषदुद्यानकेलिकलकण्ठीम् आगमविपीनमयूरीम् आर्याम् अन्तर्विभावये गौरीं दयामाना दीर्घनयनां देशिकरूपेण दर्शिताभ्युदयमां वामकुचनिहितवीणां वरदां सङ्गीतमातृकां वन्दे श्यामातनुसौकुमार्यां सौन्दर्यानन्दसम्पदुन्मेषां तरुणीमकरारुणापुरां मदजलकल्लोललोचनां वन्दे नखमुखमुखरिवितवीणानादरसास्वादानवन उल्लासं मुखमम्बुमोदयतु मां मुक्ताताटङ्कमुक्तहसितं ते सरिगमपदनिरतां तां वीणासङ्क्रान्तकान्तहस्तां तां शान्तां मृदुलस्वान्तां कुचभरतां तां नमामि शिवकान्ताम् अवटुतटघटितचूलिताडिततालिपळासताटाङ्कां वीणावादनवेलाकम्पितशिरसं नमामि मातङ्गीं वीणारवानुषङ्गां विकचमुखाम्बोजमाधुरी भृङ्गां करुणापूरतरङ्ग कलये मातङ्गकन्याकपाङ्गां मणिभङ्गमेचकाङ्गीं मातङ्गीं नौमि सिद्धमतङ्गीं यौवनवनसारङ्गीं सङ्गीताम्बोरुहनुभवभृङ्गीं मेचकमासे चणकं मिथ्यादृष्टां भागां ते मतस्तव स्वरूपमङ्गलसङ्गीतसौरभं मान्ये नवरत्नमाल्यमेतद्रचितं मातङ्गकन्यकभरणं यः पठति भक्तियुक्तः सः भवेद्वागीश्वरः साक्षात् इति कालिदासकृतश्रीश्यामल नवरत्नमालिका स्तोत्रं सम्पूर्णम्। ओं श्री श्यामलाये नमः।